శ్రీ గురుభ్యో నమః. హరి ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతిభిస్వేదదాననం ప్రణో దేవీ సరస్వతి వాజేభిర్వాజినీవతే ధీనామవిత్రయవతు గణేశాయ నమః సరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. హరి ఓం భద్రం కర్ణేభిః శృణుయామ దేవాః భద్రం పశ్యేమాక్షభిర్యజత్రాః స్థిరైరంగైస్తుష్టభాగం సస్తనూభిः వ్యశేమ దేవహితం యదాయుః స్వస్తి న ఇంద్రో వృద్ధశ్రవాः స్వస్తి నః పూషా విశ్వవేదాః స్వస్తి నస్తార్క్ష్యో అరిష్టనేమిః స్వస్తి నో బృహస్పతిర్దధాతు. ఓం శాంతి శాంతి శాంతి. నమస్తే గణపతయే త్వమేవ ప్రత్యక్షం తత్వమసి త్వమేవ కేవలం కర్తాసి త్వమేవ కేవలం ధర్తాసి త్వమేవ కేవలం హర్తాసి త్వమేవ సర్వం ఖల్విదం బ్రహ్మాసి త్వం సాక్షాదాత్మాసి నిత్యం ఋతం వచ్మి సత్యం వచ్మి అవత్వం మాం అవవక్తారం అవశ్రోతారం అవధాతారం అవధాతారం అవానుచానమవశిష్యం అవపశ్చాతాత్ అవపురస్థాత్ అవోత్తరాతాత్ అవదక్షిణాతాత్ అవచోర్ధ్వాతాత్ అవాధరాతాత్. సర్వతో మాం పాహి పాహి సమంతాత్. త్వం వాङ्मयस्त्वं చిన్మయః త్వమానందమయస్త్వం బ్రహ్మమయః త్వం సచ్చిదానందాద్వితీయోऽసి త్వం ప్రత్యక్షం బ్రహ్మాసి త్వం జ్ఞానమయో విజ్ఞానమయోऽసి. సర్వం జగదిదం త్వత్తో జాయతే సర్వం జగదిదం త్వత్తస్థిష్టతే సర్వం జగదిదం త్వయి లయమేష్యతే సర్వం జగదిదం త్వయి ప్రత్యేతి. త్వం భూమిరాపో నలో నిలో నభః త్వం చత్వారి వాక్పదాని త్వం గుణత్రయాతీతః త్వం అవస్థాత్రయాతీతః త్వం దేహత్రయాతీతః త్వం కాలత్రయాతీతః త్వం మూలాధారస్థితోऽసి నిత్యం త్వం శక్తిత్రయాత్మకః త్వాం యోగినో ధ్యాయంతి నిత్యం. త్వం బ్రహ్మాస్త్వం విష్ణుస్త్వం రుద్రస్త్వం ఇంద్రస్త్వం అగ్నిస్త్వం వాయుస్త్వం సూర్యస్త్వం చంద్రమాస్త్వం బ్రహ్మభూర్భువస్సు పరోం గణాదీం పూర్వముచ్చార్య వర్ణాదీం సదనంతరం అనుస్వారః పరతరః అర్ధేందులసితం తారేణ రుద్ధం ఏతత్తవ మనుస్వరూపం గగారః పూర్వరూపం అకారో మధ్యమరూపం అనుస్వారస్యాన్త్యరూపం బిందురుత్తరరూపం నాదసంధానం సగుంహితా సందే తైషా గణేశ విద్యా గణకరిషి నిశ్రుద్గాయత్రీ ఛందః గణపతిర్దేవతా. ఓం గం గణపతయే నమః. ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతే ప్రచోదయాత్. ఏకదంతం చతుర్హస్తం పాశమంకుశధారిణం రథం చ వరదం హస్తైర్విభ్రాణం మూషకధ్వజం రక్తం లంబోదరం శూర్పకర్ణకం రక్తవాససం రక్తగంధానులిప్తాంగం రక్తపుష్పై సుమూజితం భక్తానుకంపినం దేవం జగత్కారణమచ్యుతం ఆవిర్భూతం సృష్ట్యాదో ప్రకృతే పురుషాత్ పరం
एवं ध्यायति यो नित्यं स योगी योगिनां परः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः स्वर्णाय नमः स्वर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रं सद्यो जातं प्रबध्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतगमनाय नमो मनोत्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरधनेभ्यः सर्वेभ्यः सर्वगर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दी प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् भद्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंह प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्य प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्नि प्रचोदयात् महादेवे च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्ग प्रचोदयात् ईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्व प्रचोदयात् साई रामाय विद्महे आत्मा रामाय धीमहि तन्नो बाबा प्रचोदयात् आञ्जनेयाय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वः परमान् नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषत्वद्विश्वपदेमदे पदं विश्वस्यात्मेश्वरगं सात्मदगं शिवमच्युतं नारायणं महात्मेयं विश्वात्मानं नारायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरोऽध्याता ध्यानं नारायणः परः यस्य किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिस्तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्यं कविगुं समुद्रयन्तं विश्वसम्भवं पद्मकोशप्रदेशाशकं हृदयं चाप्यसामुखम् अधोनिश्चाविदस्यान्तेनाभ्यामुपरितिष्ठते कालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततकं शलाविस्तलं भत्याघोष
षोडशसन्निभम् अस्यान्ते ससरकम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभग्भुवजन् तिष्ठन्नाहारमजरकविः तिर्यघोर्दमदशायिरश्मयस्तस्य सन्तता सन्धावयतु सन्देहमापाततलमस्तकः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः नीलतोयनमध्यस्था विद्युल्लेखे भवाश्वः देवानुशोकवत्तन्वे भेदाभास्वतृणोमम तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स हरिसेन्द्र परमेश्वराढ हृदकं सत्यं परं ब्रह्म पुरुषं कृष्णमङ्गलम् अर्धरेदं विरोभाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् जातवेदसे सुनवामसो मराते हतो नितः दिवेदा सनः परिषद दुर्गानि विश्वानावे वसन्तन्दरिताद्धग्ने तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरतरते नमः अग्ने त्वं वारयानभ्यो अस्मान् स्वस्तिभिर्दुर्गानि विश्वा भूस्तवृत्वे बहुलानुर्वे भवातोकायतनयाहियो विश्वाणिनो दुर्गः जातवेदस्सिन्धुन्ननावादुर्गादिवर्जे अग्ने त्रिवन्मनसा गृणानोऽस्माकं बोध्यमिदाधनूनां प्रथनाजितकं सहमानमुग्रमग्निकं भुवे परमात्ताद् तनः परिषद दुर्गानि विश्वाशामद्देवो अतिदुरितात्यग्ने प्रत्नोऽशिगमेभ्योत्परेषु धनात्सहो दानव्यच्चतस्य स्वाञ्च अग्नेर्धनमं विप्रय स्वास्मभ्यं ततो भगवाय तस्व गोभिर्दुष्टमयि शक्तं तवेन्द्रविष्णोर्नुसन्तरेम आगस्य वृष्टिमपि सम्पदानो वैष्णवें लोकहिमादयन्ताम् आत्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ मेधा देवी दुषमाणा नाघात् विश्वासी भद्रासु मनस्यमाना त्वया जुष्टानुतमाना दुरुक्तान् बृहत्वदेव विदते सुवीराः त्वया जुष्टरशर्भवति देवि त्वया ब्रह्मा गतश्रेयहृतत्वया त्वया जुष्टश्चित्रं विन्दते वसुधानो जगत्वद्रविणो न मेदे मेधां महीन्द्रो ददातु मेधान् देवी सरस्वते मेधां मे अश्विना भुवावादत्तां पुष्करस्वता अप्सरासु जया मेधा गन्धर्वेषु जयन्मनः दैवीः मेधा सरस्वते सामां मेधा स्वाहा आमहं मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगदीशगम्याम् ऊर्जस्वते वयसा बिन्वमाना सामां मेधा सुप्रतीकासु सन्ताम् मयि मेधां मयि प्रजा मयि अग्निर्तेजो ददातु मयि मेधां मयि प्रजा मयि इन्द्रियं ददातु मयि मेधां मयि प्रजा मयि सूर्यो भ्राजो ददातु हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् कर्मणा न प्रजया धनेन त्यागेनैके मृतत्वमानशो हरेण नागं निहितं गुहायां विभ्राजते तद्गतयो विशन्ति वेदान्तविज्ञानगुणज्ञधार्था सन्न्यासयोगाद्यतयः शुद्धसत्त्वाः हे ब्रह्मलोके सुपरान्तकाले परामृतात् परिमुच्यन्ति सर्वे अग्रं विभावं परमेश्वबोधं यत्पुण्डरीकं पुरमद्यतघ्रस्तम् तत्रापि सघ्रं गगनं विशोघस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते स प्रतिष्ठितः तस्य प्रकृतिलीनस्य परस्य महेश्वरः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यबहुतो नैषभे नमः नमस्ते अस्तु धन्वने बाहभ्यामुदधे नमः या तेषु शिवतमा शिवं बभूवधे तनुः शिवाधनव्यायातवदयानो रुद्रमिळय या ते रुद्रशिवाधनो रघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिजागसी यामिषुं गिरिशन्तहस्ते बिभर्षस्तभे शिवान् गिरिध्रतां गुरुमाहिनं सी पुरुषं जगत् शिवेन वचसाद्वा गिरिशाच्छावदामसि यथा नः सर्वविद्यगदयक्ष्मघुं सुमना असत् अध्यवोधतति भक्ता प्रथमो दैव्योऽभिषग अहीकुश्च सर्वान् जम्बयन् सर्वाच्चयातु धान्यः असौ यस्ताम्रो अरुणोदबभ्रस्तु मङ्गलः ये क्षेमागुं रुद्रापितो दीक्षश्रता सहस्रसो वैशाखं धीमहे असौ व्योमसर्पदिनीलघ्रीभो विलोहितः उदैनं गोपादृशन्नदृशन्नदहर्षः
उदैनं विश्वाभूतानि च दृष्टो मृळयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अहो ये अस्य तत्त्वारोहं तेभ्यो करन् नमः प्रमुञ्चतन्मनस्तमुयोराग्नियोर्जास्य देहस्तैषभः पराथा भगवो मम अवतत्यतनुस्त्वगुं सहस्राक्षरुदे निशीरशल्याणामुखाशिवो न सुमना भव यज्ञन्धनुर्गवर्धिनो विशल्यो बाणभागुं हुत अनेसन्नस्य समापुरुष्य निषङ्गतिः या ते धर्मे दुष्टमहस्ते भवोवधेदनो तयास्मान् विश्वतस्त्वमयक्मया परिभुज नमस्ते अस्त्वाय धायानाथताय धृष्णमे भवाभ्यामुदधे नमो बाहुभ्यां तवदन्वने हरिधेदन्वनाय दरस्मान् विनक्तु विश्वतः अधो यदुष्टभारे अस्मन्निदेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय खगलाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः हर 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 ओम नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे हरीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः ताराय नमः शम्भवे भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमः कीर्त्याय मूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय च नमः आधार्याय च लाभ्याय च नमः शक्याय च न्याय धर्मस्य गत्याय च प्रभात्याय च ओम त्र्यम्बकं यजामहे सुगन्धिं पुण्यवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ओम त्र्यम्बकं यजामहे सुगन्धिं पुण्यवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ओम त्र्यम्बकं यजामहे सुगन्धिं पुण्यवर्धनम् मृत्योर्मुक्षीयमामृतात् संच मे मयश्च मे प्रियं च मे अनुकामश्च मे कामश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे ध्रेमश्च मे विश्वं च मे माच्च मे संविच्च मे ज्ञात्रं च मे सोच्च मे प्रसोच्च मे ध्रेरं च मे लयश्च मरुदं च मे अमृतं च मे यक्ष्मं च मे नामयश्च मे देवादुश्च मे दीर्घायुध्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुदिनं च मे ओम सहस्रशीरुषा पुरुषः सहस्रात् सहस्रभात् तमोमिं विश्वतो वृत्वा अत्यतिष्ठत्दशाङ्गुणं पुरुष एवेदकं सर्वं यद्भूतं यश्च भव्यं उदामृतत्वस्य शानः यदन्नेनातिरोहति एतावाणस्य महिमा अधोऽध्यायागश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्त्वोदयेत् पुरुषः पादोऽस्येहाद्भवात् पुनः ततो विश्वं गक्रामदे शासनानशने अभि तस्मादिज्ञातयत विराजोऽधिपुरुषः सजातोऽत्यरिष्यत पश्चाद्भूमिमतो परः यत्पुरुषेण हविषा देवा यज्ञमदन्वतः वसन्तोऽस्यासीराध्यं ग्रीष्महिद्मशरद्दभिः सप्तास्यासन् परितयः त्रिसप्तक्समितघृताः देवा यत्यज्ञन्दन्वानाः अभद्नन् पुरुषं पशु तं यज्ञं बर्हिषे प्रोक्षन् पुरुषं जातमकृतः तेन देवाय दन्ता साध्यार्षयश्च तस्माद्यज्ञात् सर्वभूतः सम्प्रतं बृहदाध्यम् अशोकश्चागश्चक्रे वायव्याने आरण्यान् ग्राम्यांश्च तस्माद्यज्ञात् सर्वभूतः ततः सामानि दग्धरे छन्दागं दग्धरे तस्मात् अधस्तस्मान् जायत तस्मादस्माजायन्त एके शोभयादतः गावो हदग्धरे तस्मात् तस्माद्ध्याता अजावयः तत्पुरुषं विदुः कथिताभ्यकल्पयन् मुखं जीवस्य गौ बाहु काहुरुपादा उच्चयते ब्राह्मणोः समुखमासीत् बाहुराजन्यकृतः ऊरुदस्य त्वैश्यः अभ्यागं शूद्रो जायत चन्द्रमामनसो जातः चक्षुः सूर्यो जायत गादेन्द्रस्य अग्निश्च
प्राणाद्वायुर्जायत ताभ्यामासिदन्तरिक्षं शेष्णोऽद्यो समवर्तत तद्भ्याम्बोनिर्दस्तोत्राहात् तथा लोकागं कल्पयन् वेदाहमेदं पुरुषं वेदान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विजित्यधीरः नामानि कृत्वा विवदनीयदास्नेः दाता पुरस्ताद्दमुदाजहार सक्लप्रविद्वान् परिसच्चतस्रजः त्वमेवं विद्वान् मृतये भवते नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ये अनागं महिमानि सृजन्ते यत्र पूर्वे साध्या सन्ति देवाः ॐ नमो नारायणाय ॐ अभ्यः सम्बोधप्रदव्येरदाच्च विश्वकर्मणः समवर्तदादि तस्य त्वष्टा विदुद्रूपमेधे तत्पुरुषस्य विश्वमाजानमग्रेः वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वान् मृतः भवते अन्यः पन्था विद्यते येनाय प्रजापतिश्चर्तिगर्भेऽन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं परेर्चेनां वदमिच्छन्ति वेदसः यो देवेभ्यः दमते यो देवानां पुरोहितः ऊर्वो यो देवेभ्यो जातः नमोर्षाय ब्राह्मणे वृषं ब्राह्मं जनयन्तः देवाग्रे तद्ब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसः हरेश्चत लक्ष्मेश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्याक्तम् इष्टं मनिषाणाम् अमुं मनिषाणाम् सर्वं मनिषाणाम् अच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदहे दैवीर्स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ओर्ध्वं जगादुवेशनम् ॐ शान्ति शान्ति शान्तिः सहना भवतु भुनतो ॐ शान्ति शान्ति शान्तिः यदक्षरपदं भ्रात्राहीनं द्वयद्भवेत् तत्सर्वं संयतां देवनारायणि नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्वदा ईश्वर अपराधसहस्राणि क्रियन्ते हर्निजं मया दासोऽहमिति मामत्वा क्षमस्वदा ईश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षता ईश्वर हरिः ओं दत्तश्री साईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः
बाबा साई बाबा साई बाबा तीनों के दुख हरते बाबा तीनों के दुख हरते बाबा बाबा साई बाबा बाबा साई बाबा राम ही बाबा कृष्ण ही बाबा ही बाबा कृष्ण ही बाबा देही नारायण बाबा शिवासिनी चिर सुखदायिनी शिवासिनी चिर सुखदायिनी जय जय काली जय काली जय काली
वासिनी चिर सुखदायिनी शांति वासिनी चिर सुखदायिनी जय साई भंडारी बाबा शिव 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 साई बाबा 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 पावन साई बाबा दीन गयाला दीन पावन साई बाबा
गोविंद गोविंद गोपाल नंदना ओम नमो भगवते वासुदेवाय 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 ओम नमो भगवते वासुदेवाय
बोलो बोलो सब मिल बोलो ओम नमः शिवाय। बोलो सब मिल बोलो ओम नमः शिवाय। ओम नमः शिवाय ओम नमः शिवाय। बोलो सब मिल बोलो ओम नमः शिवाय। बोलो बोलो सब मिल बोलो ओम नमः शिवाय। जूठ जटा में गंगाधारी, जूठ जटा में गंगाधारी, त्रिशूलधारी डमरू बजाए, त्रिशूलधारी डमरू बजाए, डमरू डमरू बजाए, डम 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 डमरू बजाए। श्यामल कोमल श्यामल कोमल राम राम जय राम साई राम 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 साई श्यामल कोमल प्रभु राम जय राम साई राम राम राम। दशरथ नंदन राम साई दया सागर राम। दशरथ नंदन राम साई दया सागर राम। दया सागर राम। दया सागर राम। राम साई राम राम।
साई राम राम। हीरों के तुम राम साई राम राम राम। राम साई श्यामल कोमल शांति शांति शांति। समस्त लोका सुखिनो भवन्तु। समस्त लोका सुखिनो भवन्तु। समस्त लोका सुखिनो भवन्तु। ॐ शान्ति शान्ति शान्ति। जय बोलो भगवान श्री सत्य साई बाबा जी की।